ओम हिरण्यवर्णां ह्रीणीं सुवर्णरजतसरोजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावोह तामावोह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयङ्गामशुभं पुरुषानहम् अश्वपूर्वां प्रोथमधियां हस्तिनारप्रबोधिनीं श्रियं देवी बहुवये शरीरमा देवी जूषरां कां सोऽस्मितां हिरण्यप्राकारामार्द्राञ्ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह बहुवये श्रियं चन्द्रां प्रोभासां राज्वलन्तीं श्रियं लोके देवज्योष्ठामुदारां तां पद्मिनीमीं शरणमहं प्रपदे लक्ष्मीर्मेण शितान् त्वां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तो रायां शोभाया ओ लक्ष्मीः त्वयैतमान् देवतः कीर्तिश्रवणिनाथः प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्ध्यन्तरातु मे क्षुत्पिबाधामलान् ज्येष्ठामो लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्णुत मे गृहात् गन्धर्वारान्तुरादर्शान् नित्यपुष्टाङ्गरीषिणीं ईश्वरीं सर्वभूतानां तामिह पुव्ये श्रियं मनसः काममाकूतिं वाचसत्यमोषीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयितायिषाः कर्दोमेन प्रजाभूतामेधं भवकर्दमा श्रियं वास्य मे कुले मातरं परमालिनीम् आपस्रयन्तु स्निग्धानि चिक्लीतसु मे गृहे निशो देवीं मातरं श्रियं वास्य मे कुले आर्द्रां यः करणीयष्टिं सुपर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावोह आर्द्रान् पुष्करिणीं पुष्टिं पिङ्गलां पनुमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावोह तां आवोह जातवेदो लक्ष्मीमनवगामिनीं अस्यां हिरण्यं प्रभूतिं गावो दास्योश्वान् विन्देयं पुरुषानहं यशुचिः प्रियतो भूत्वा जुह्यादाज्यमनवहं श्रियः पञ्चदहर्चं च श्रीकामसुरञ्च वेद